नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। गरुडमखिलवेदनीडाधिरूढं विशत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठीकृतस्कन्धमीडे स्वनीडागतिप्रीतरुद्रासुकीर्तिस्थनाभोगगाढोपगूढस्फुरत्कण्टकव्रातवेधव्यथा वेपमान द्विजिह्वाधिपाकल्पविश्वार्यमाणस्फटावाटिका रत्नरोचिश्छटा राजिनीराजितं।